श्री परमात्मने नमः अथ चतुर्थोऽध्यायः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययां विवस्वान्मनवे प्राह मनोरिक्ष्वा कवे ब्रवेद् एवं परम्पराप्राप्ता मिमं राजर्षयो विदोः सकाले महता योगो नष्ट परन्तप स एवायं मया तेज्य योगः प्रोक्तः पुरातनः भक्तो सीमे सखा चेते रहस्यं एतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिते श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्माने तव चार्जुना तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन् नैव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानेर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यह परित्राणाय साधूनां विनाशाय च दुष्कृता धर्मसंस्थापनार्थाय सम्भवा युगे युगे जन्मकर्म च मे देव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नेति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम पार्थ पार्थसर्वशः काङ्क्षन्तः कर्मणां सिद्धे यजन्त इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्णं मया श्रेष्ठं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययं न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां योभिजानाति कर्मभिर्न स भज्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्म तस्मात्त्वं पूर्वैः पूर्वातरं कृतां किं कर्म किमकर्मेति कवयोऽप्यत्र मोहितः तत्ते कर्म प्रवक्ष्यामि यस् मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहनाकर्मणो गतिः कर्मण्यकर्म यः पश्ये दकर्मणि च कर्मयः सबुद्धिमान्मनुष्येषु सयुक्तः युक्तः कृष्णकर्म कृत् यस्य सर्वे समारम्भः कामसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधः चक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्य विप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यप्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषां यदृच्छालाभसन्तुष्ट द्वन्द्वातेतो विमत्सरः समःसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्मसमाधिना देवमेवापरे यज्ञ योगिनः पर्युपासते ब्रह्मज्ञाह्वपरे यज्ञम् यज्ञेनेवोपजुह्वते श्रोत्रादेनेन्द्रियाहिनन्ये संयमाग्नेषु जुह्वते शब्दादीन्विषयानन्य इन्द्रियाग्नेषु जुह्वते सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नो जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रतः अपाने जुह्वति प्राणम् प्राणे पानं तथा परे प्राणापानगतेरुद्ध्वा प्राणायामपरायणः अपरे नियताहारः प्राणान् प्राणेषु जुह्वते सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञशेष्टामृतभुजो यान्ति ब्रह्मसनातन नायं लोकोऽस्त्ययज्ञस्य कुतोन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वीतता ब्रह्मणो मुखे कर्मजान्विदितान् सर्वा नेवं ज्ञात्वा विमोक्षसे श्रेयान्द्रव्यमया ज्ञा ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ज्ञात्वा न पुनर्मोह मेवं व्यास्यसि पाण्डवा येन भूतान्यशेषेण द्रक्षस्यात्मन्यथोमये अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसे अथै धांसे समिद्धोऽग्नेर्भस्मसात्कुरुतेऽर्जुन सर्वकर्माणि सर्वकर्माणे भस्मसात्कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्वयं योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धावान् लभते ज्ञानम् तत्परः संयतेन्द्रियः ज्ञानं, संयते ज्ञानं लब्ध्वा शान्ते मचिरेणाधिगच्छते यज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यते नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंन्यस्तकर्माणं ज्ञानसंशेन संशयम् आत्मवन्तं न कर्माणि निबध्नन्ते धनञ्जय तस्मादज्ञानसम्भूतं रित्थं ज्ञानासिनात्मनः चित्त्वेन संशयं योग मा भारत ॐ तच्छदिते श्रीमद्भगवद्गीतासु सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसंन्यासयोगो नाम चतुर्थोऽध्यायः